श्रेष्ठतम जगत्मने हदेः ओम हदेः ओम अग्नादागीतानो हव्यदाधदे निहोता सत्यपर्यजि हदेः ओम हदेः ओम शनो देवी रविष्ठर आपो भवन्त भीतरे संयोरभिस्तमन्त्वनः हदेः ओम हदेः ओम ओमित्यग्रे व्याहरेत् नमैति तस्यात् नारायणादेत्युपरिष्ठात् ओमित्येकाक्षरम् नमैति द्वे अक्षरे नारायणादेत् पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरम् पदम् यो वै नारायणस्याष्टाक्षरम् पदमध्येति अनपप्रवः सत्त्वमाजुरेति विन्दते प्राजापत्यम् राजस्पोषम् गौपत्यम् ततोऽमृतत्वमस्तुते ततोऽमृतत्वमस्तुतदिति यदेवम् वेद नित्युपनिषत् हतकर्माण्याचाराध्यानगृह्यन्त उदकेन पूर्वपक्षाः पुण्याहेषु कार्याणि यज्ञोपवीतिना अप्रदक्षिणम् चामो भागम् रघुवीर महाबलम् द्वितीयेन महता धाम् त्वम् रामम् छत्रावृतानम् तम् दृष्ट्वा शत्रुहम् तारम् हर्षीणाम् सुखावहम् बभूवकृष्टा वैदेही वत्तारम् परिषस्वरे सर्वलोकशरज्ञाद राघवाच महात्मने निवेदतु माम् क्षिप्रम् विभीषणमुपस्थितम् तासामाविरभोचवरिस्वजमानमुखाम्बुजाः पीताम्बरधरस्वग्वी साक्षान् मन्मथमन्मतः वैकुण्ठेतपदे लोकस्यासा हर्दम् जगत्पतीः आस्ते विष्णुरचम् चात्वा भक्तैर्भागवतैः सह ज्योतिम् च विष्टर्भुवनानि विष्टर्वनानि विष्टर्गिरजादिशस्य नद्य समुद्रास्य सजीव सर्वम् यदस्ति यन्नास्ति किपरवर्य माध्यापि परमानन्दम् त्यक्त्वा वैकुण्ठमुद्धमम् स्वामि पुष्करणीतीरमजा सह मोदते वेङ्कटाद्रिसमम् स्थानम् ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समोदेव न भूता न भविष्यति नमस्तस्मै वराहाज लीलजोद्धरते महीम् खुरमध्यगतोदस्य मेरुकणकनाधते फाल्गुणे मासि पूर्णादामुत्तरक्षयम् दुवासरे गोविन्दराजोपगतान् प्रातुरासी महाभुने पद्मापद्मसरोमध्ये प्रसन्नवदने क्षण धातुरासे जगन्नाथम् पश्यन्ति प्रियदर्शन भोगिराजगिरिम् गत्वा स्वामि पुष्करणी तटे रमते रमदे कान्ते रमदीयस्ति अपतिः तन्नाळ् उडयाम् इरिन्दा सिंहासनमाम् इन्नाळ् मरवडियाम் நீல்கடலள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புழுகுமனையாம் திருமார்கரவு சென்னாள் குடையாம் இருந்தால் சிங்காசனமாம் இந்நாள் மறுபடியாம் நீள்கடலள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புழுகுமனையாம் திருமார்கரவு ॐ अखिल भुवन जन्मस्तेम भङ्गादिरीले विनत विविध बोधवरातरक्षैकदीक्षे श्रुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् श्रीमुषी भक्तिरूपा परित्राणाय साधूनां विनाशाय च चतुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे श्रीमाधवाङ्गिरिरतत्वर नित्य सेवा प्रेमा विलास रफदाङ्गुसा पादभक्तम् कामादितोटकरमात्मपदाश्रितानाम् रामानुजम् यतिपतिम् प्रणमाभिमूर्धनाम् शरणमुपगतानाम् मानभानाम् सुराणाम् अबलव्रतमीसम् सच्चिदानन्दरूपम् दिनकर शतकोटि प्रख्यकोटिरत्रम् दिनिललितपदाब्जम् पावजे श्रीनिवासम् आदिदेवजगन्नाथ पुराण पुरुषोत्तमा अनन्तदेवदेवेशा नमस्ते गरुडध्वजा क्षीरगर्याम् महापुर्याम् ताम्रपर्युत्तरे तटे त्रिणीमूलधाम्ने श्रीशतकोपाजमङ्गलम् विश्वाराधितवेङ्कटेशवरद श्रीमन्तजावारिधे स्वामिन्नद्वुतचर्यभागभमिदम् पञ्चाङ्गमाकन्यताम् सौमुक्त्याद्भवदीय सन्निधिभवम् यः शृण्वताम् देहिनाम् आरोग्यानि ममोकसम्पदुतटे कुर्वन्ति सर्वे ग्राहाः अद्योदयश्रुतमार्ताण्डमण्डलोदरादि स्वस्थस्त्रीचान्द्रमानेन श्रीहेमलम्बिनाम संवत्सरः उत्तराधनम् हेमन्तर्तुः पुष्यमासः
ఆంగ్ల సంవత్సరం 2018 నేడు జనవరి నెల 16వ తేదీ మై నెల 2వ తేదీ మంగళవారము అమావాస్య 60 పూజ్యం పూర్వాషాఢ నక్షత్రం 31 35 వ్యాఘనామయోగము 6:50 చతుష్పత్తుకరణము 8:13 కడుపు పండగ శ్రీ గోదావరి ప్రణయనోత్సవం తిరుమల శ్రీవారి పార్వేట మంటపమునకు వేయించేడుట శ్రీ పురంధరదాసు ఆరాధనోత్సవం భోజ్యం 4:30 రేపటి దినం జనవరి నెల 17వ తేదీ శ్రీ నెల 3వ తేదీ బుధవారము అమావాస్య 7:09 వరకు ఉత్తరాషాఢ నక్షత్రం 9:58 వరకు హర్షనామయోగము 8:02 నాగవకరణము 18:08 తిరుపతి గోవిందరాజ స్వామి వారి సన్నదిలో అధ్యానోత్సవ ప్రారంభం భోజ్యం 4:20 పునఃశ్రవణము నేడు జనవరి నెల 16వ తేదీ శ్రీ నెల 2వ తేదీ మంగళవారము అమావాస్య పూర్వాషాఢ నక్షత్రం వ్యాఘనామయోగం చతుష్కరణము తిరుమల శ్రీవారి ఆరువేట మండపం వేంచేపు చేయుట శ్రీ పురంధరదాస ఆరాధనోత్సవం శ్రీ గోదావరి పరిణయోత్సవం భోజ్యం 4:30 కాలే వర్షదు పర్జన్యగా పృథివీ సస్యశాలిని దేశోజం క్షోభరహితో బ్రాహ్మణ సంతనిర్భయాః స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమహేశాః గోబ్రాహ్మణేభ్య సోమస్తురిజ్యం లోకా సమస్త సుఖినో భవంతు. శ్రీవారి ఆదాసు తిరుమల దేవస్థానం.